श्रीकृष्णमङ्गलस्तोत्रम्। मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम्। मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम्। मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम्। मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम्। मङ्गलं देवदेवाय वासुदेवाय मङ्गलम्। मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम्। मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम्। मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम्। मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम्। मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम्। मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम्। मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम्। मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम्। मङ्गलं क्रीडते स्त्रीभिः कुन्दरूढाय मङ्गलम्। मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम्। मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम्। मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम्। मङ्गलं मागधजिते द्वारकेशाय मङ्गलम्। मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम्। मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम्। मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम्। पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम्। मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम्। मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम्। मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम्। मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम्। मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम्। मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम्। मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम्। मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम्। मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम्। मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम्। मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम्। मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम्। मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम्। मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम्। मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम्। मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम्। मङ्गलं देवदेवाय वासुदेवाय मङ्गलम्। मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम्। मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम्। मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम्। मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम्। मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम्। मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम्। मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम्। मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम्। मङ्गलं क्रीडते स्त्रीभिः
कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम् मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम् मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम् मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम् मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम् मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम् मङ्गलं देवदेवाय वासुदेवाय मङ्गलम् मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम् मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम् मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम् मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम्
मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलं मङ्गलं विश्वगुरवे कृपावासाय मङ्गलं मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलं मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलं मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलं मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलं मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलं मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलं मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलं मङ्गलं यदुनाथाय दीनानाथाय मङ्गलं मङ्गलं देवदेवाय वासुदेवाय मङ्गलं मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलं मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलं मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलं मङ्गलं वत्सपालाय विश्वपालाय मङ्गलं मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलं मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलं मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलं मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलं मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलं मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलं मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलं मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलं मङ्गलं मागधजिते द्वारकेशाय मङ्गलं मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलं मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलं मङ्गलं नैकरूपाय नरदैत्याय मङ्गलं पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलं मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलं मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलं मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलं मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलं मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलं मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलं मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलं मङ्गलं विश्वगुरवे कृपावासाय मङ्गलं मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलं मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलं मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलं मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलं मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलं मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलं मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलं मङ्गलं यदुनाथाय दीनानाथाय मङ्गलं मङ्गलं देवदेवाय वासुदेवाय मङ्गलं मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलं मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलं मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलं मङ्गलं वत्सपालाय
विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रीभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम् मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम् मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम् मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम् मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम् मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम् मङ्गलं देवदेवाय वासुदेवाय मङ्गलम् मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम् मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम् मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम् मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रीभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम्
मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम् मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम् मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम् मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम् मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम् मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम् मङ्गलं देवदेवाय वासुदेवाय मङ्गलम् मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम् मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम् मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम् मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम् मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम् मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम् मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम् मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम् मङ्गलं यदुनाथाय
दीनानाथाय मङ्गलम् मङ्गलं देवदेवाय वासुदेवाय मङ्गलम् मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम् मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम् मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम् मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम् मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम् मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम् मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम् मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम् मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम् मङ्गलं देवदेवाय वासुदेवाय मङ्गलम् मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम् मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम् मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम् मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते
द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम् मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलम् मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलम् मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलम् मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलम् मङ्गलं यदुनाथाय दीनानाथाय मङ्गलम् मङ्गलं देवदेवाय वासुदेवाय मङ्गलम् मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलम् मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलम् मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलम् मङ्गलं वत्सपालाय विश्वपालाय मङ्गलम् मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलम् मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलम् मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलम् मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलम् मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलम् मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलम् मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलम् मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलम् मङ्गलं मागधजिते द्वारकेशाय मङ्गलम् मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलम् मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलम् मङ्गलं नैकरूपाय नरदैत्याय मङ्गलम् पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलम् मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलम् मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलम् मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलम् मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलम् मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलम् मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलम् मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलम् मङ्गलं विश्वगुरवे कृपावासाय मङ्गलम् मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलम् मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलम्
मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलं मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलं मङ्गलं बालकृष्णाय दिव्यलीलाय मङ्गलं मङ्गलं नीलवर्णाय मातृमान्याय मङ्गलं मङ्गलं रुक्मिणीशाय जगदीशाय मङ्गलं मङ्गलं यदुनाथाय दीनानाथाय मङ्गलं मङ्गलं देवदेवाय वासुदेवाय मङ्गलं मङ्गलं नन्दपुत्राय सदानन्दाय मङ्गलं मङ्गलं पूतनाहन्त्रे लीलामर्त्याय मङ्गलं मङ्गलं शकटच्छेत्रे पद्मपादाय मङ्गलं मङ्गलं वत्सपालाय विश्वपालाय मङ्गलं मङ्गलं योगिमृग्याय गोपमित्राय मङ्गलं मङ्गलं बालगोपाय ब्रह्मविद्याय मङ्गलं मङ्गलं कमलाभर्त्रे गोपीकान्ताय मङ्गलं मङ्गलं मातृबद्धाय जडघ्नायास्तु मङ्गलं मङ्गलं क्रीडते स्त्रिभिः कुन्दरूढाय मङ्गलं मङ्गलं द्विषते क्रूरान् प्रियाक्रूराय मङ्गलं मङ्गलं वल्लवीभर्णे कंसघ्नायास्तु मङ्गलं मङ्गलं प्रीतभक्ताय विद्यावासाय मङ्गलं मङ्गलं मागधजिते द्वारकेशाय मङ्गलं मङ्गलं पार्थसुहृदे जितदैत्याय मङ्गलं मङ्गलं रुक्मिणीजाने रुक्मिणीशाय मङ्गलं मङ्गलं नैकरूपाय नरदैत्याय मङ्गलं पुत्रिणे नित्यरूपाय ब्रह्माचार्याय मङ्गलं मङ्गलं द्रौपदीड्याय मानदायास्तु मङ्गलं मङ्गलं प्रियभक्ताय भक्तपालाय मङ्गलं मङ्गलं दिशते कामान् विप्रप्रार्थ्याय मङ्गलं मङ्गलं शिष्टपालाय भारघ्नायास्तु मङ्गलं मङ्गलं मायिने माय सारथ्यायास्तु मङ्गलं मङ्गलं पूर्णरूपाय गीताचार्याय मङ्गलं मङ्गलं विश्वरूपाय योगिध्येयाय मङ्गलं मङ्गलं विश्वगुरवे कृपावासाय मङ्गलं मङ्गलं ज्ञानरूपाय सर्वाभिज्ञाय मङ्गलं मङ्गलं सर्वशक्ताय महासत्त्वाय मङ्गलं मङ्गलं दिव्यवीर्याय माहेश्वर्याय मङ्गलं मङ्गलं तेच्युतायाय सत्कुलत्राणाय मङ्गलम् इति श्रीकृष्णमङ्गलस्तोत्रम् सम्पूर्णम्।